नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द। हिरण्याक्षं तावद् वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घा परिमिते। भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम्। समायामि विष्णोर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः। नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदकात्। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन्। महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्था मृदविधौ। गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियथा। रणालोकौत्सुक्यात् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे। गदोन्मर्ते तस्मिन् तव खलु गदायां दितिभुवो गदाद्घाताद् भूमौ झटिति पतितायामहह भोः। मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे। ततः शूलं काल प्रतिमरुषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात्। समारुष्टो मुष्ट्या स खलु वितुदं त्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः। भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रहृतिभिरभिघ्नन्तमसुरं कराङ्घ्रेण स्वेन श्रवणपदमूले निरवधिः। महाकायः सोऽयं तव करसरोजप्रमथितो गलद्रक्तो वक्त्रात् अपतदृशिभिः श्लाघितहतिः। तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रा सान्द्राभिः स्तुतिभिरनुरन्वन्ध्वरतनुं। त्वचिच्छन्दो रोम स्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोऽघ्रौ सृगपि वदने चोदर इडा। ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः। मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन्। स्वधिष्णं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवा गजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय।
समये खलु तत्र कर्दमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्भ्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्भ्रं विलसत्केलिसरोजपाणिपद्मं हसितो लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाया स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षं मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिवृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादं स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तुगिरा भवन्निषेवा निरतायामथ देवहूत्या कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतानि अपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैः नाज्यते पूरुषोऽयं यदि तु सजति तस्या तद्गुणास्तं भजेरन् मदनुभजन तत्त्वा लोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपातैः आसनाद्यैर्मदङ्कं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलये तानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैर्कीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैकुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं
पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्योपगामी मयि निहितमकामं कर्म तूदक्पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्या देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं त्वद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्वभक्तिम्। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। दक्षो विरिञ्च तनयोऽथ मनुस्तनूजा लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश दधौ पितृषु स्वधां च स्वाहां भवेद्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करात् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्याय निर्मित तपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन् उपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् भदरिकाश्रममध्यवात्सीः शक्रोत ते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम् कामो वसन्तमलया निलबन्धुशाली कान्ताकटाक्ष विशिखैर्विकदस्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गज वसन्त सुराङ्गनाभो मन्मानसन्त्विह जुषद्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामथैषां प्रादर्शय स्वपरिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः दत्तां त्वया च जगृहस्त्रपयैव सर्वा स्वर्वा हि गर्वशमनीं पुनरुर्वशीं ताम् दृष्टोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् तत्त्वोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनयारजोन्धो नात्याधृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धे शमर्दितमखः स तु कृत्ततिशीर्षः देवप्रसादितः राधतलब्धजीवः त्वत्पूरितक्रतुवर पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचेर्नितरामभीष्ट अन्या सुनीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगतिः शरणं गताभूत्
अङ्के पितुः सुरचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति धारवश्ये दूरं दुरुक्ति निहतः स गतो निजाम्बाम् सापि स्वकर्मगति संतरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमना क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमते पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शन प्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचुषे त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया धनधादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत् पुरुषनीत विमानयातः मात्रा समं ध्रुवपदे मुदितो यमास्ते एवं सभृत्य जनपालनलोलधीस्त्वं पातालयाधिपनिरुन्धि ममामयौघान् नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द जातस्य ध्रुवकुलगेव तुङ्गकीर्तेः अङ्गस्य व्यजनिः सुतः सवेन नाम तद्धोषव्यतितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यै उपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमतितादुदोरुदण्डात् दोर्दण्डे परिमतिते त्वमाविरासीः विख्यात पृथुरिति तापसोपदिष्टैः सूताध्यै परिणुत भावि भूरिवीर्यः वेनार्त्या कबलित सम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाध्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन्
आरब्धे शततमवाजिमेधयागे स्पर्धानुशतमखयेत्यनीचवेषः कृत्वाश्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ। रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वम्। तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देवा। सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टाः सनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी। तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन्। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। पृथोस्तु नप्ता पृथुधर्म कर्मटः प्राचीन बर्हिर्युवतौ शतद्रुतौ। प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाकुरानिव। पितुस्य सृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते। पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम्। तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः। प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम्। स्तवं जपन्तस्तममीजलान्तरे भवन्तमासे विशतायुतं समाह। भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुवमन्न शीघ्रता। तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः। पितापि तेषां गृहयात नारद प्रदर्शितात्मा भवदात्मतां ययौ। कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागापतगेन्द्रवाहनः। विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चिदद्युतिः। प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः। भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा। अवाप्य कान्तां तनया महीरुहां तया रमध्वं दशलक्षवत्सरी। सुतोऽस्तु दक्षो ननु तत्क्षणाच्छमां प्रयास्यथेति न्यगदो मुदैवतान्। ततश्च ते भूतलरोधिनस्तनून् क्रुधा दहन्तो द्रुहिणेन वारिताः। द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालां सुखिनोभिरेमिरे। अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया। अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम्। नारायण अखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेन्द्रराजादुदितो हि नाभिः। त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म। अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्यस्वतुल्यं सुतमर्थ्यमानः। स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाभर्षि विश्वमूर्ते। नाभिप्रियाय मथ मेरुदेव्यां त्वमंशतो भूदृषभाभिधानः। अलोकसामान्यगुणप्रभाव प्रभाविता शेषजनप्रमोदः। त्वयि त्रिलोके भृतिराज्यभारं
निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या त्ववर्षमेनद्व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्यो तमुनीन्द्रमध्ये विरक्तिभक्तिन्नितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृष्णाम् महीम् अहीनात्मरसाभिलीनः शयुव्रतं गो मृगकाकचर्याम् चिरं चरन्नाप्यपरं स्वरूपम् दवाहृताङ्गकुटकाचले त्वम् तापान् ममापा कुरु वातनाथ। नारायणाखिल गुरु भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द। मद्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधान वनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देव हयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम् वर्षे प्रतीचिललितात्मनि केतुमाले लीला विशेष ललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्या प्रियाय धृतकामतनुं भवन्तम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्ग्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्विधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तं त्वां भजामि भगवन् परचिन्मयात्मन् किं चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मक परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् प्लाक्षेत्करूपमैशाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनिवह्निरूपम्
क्रौञ्चेऽम्बुरूपमथवायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्गृहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुषायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द अजामिलो नाम महेसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशीला कुलटा मदाकुला स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममृत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करान् स्त्रीनभिलक्षयन् भिया पुरा मनाक् त्वत्स्मृतिवासना बलात् जुहावनारायणनामकं सुतं दुराशयस्यापि तदा त्वनिर्गत त्वदीयनामाक्षरमात्रवैभवा पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजापीतपटा मनोहराः अमुं च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यादुरुदुर्लभादमे निवारितास्ते च भवज्जनैस्तथा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशा इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यः विहिता व्रतादयः पुनन्ति पापं ननुलन्ति वासना अनन्तसेवा तु निकृन्तति द्वयी इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता यदग्रहीनाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्द कीर्तनम् दहत्यघौघान् महिमास्य तादृशः यथाग्निरेन्धांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इति ऋतैर्याम भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करवेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द प्राचेतसस्तु भगवन्नपरो हि रक्षः त्वत्सेवनं व्यधितसर्गविवृद्धिकामः आविर्बभूविथ तदालसदष्टबाहुः तस्मै वरं ददिततां च वधूमसिक्नी
तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषगे समुमोच शापम् भक्तो तमस्त्वशिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरत तस्य स विश्वरूपः तस्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीय महिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्य दवशस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिं न्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत लब्ध्वा तोषाय शेष वपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चरितोऽनुतुभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरौप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमया चितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधे भक्त्या त्वमत्वकथनै समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदं ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। हिरण्याक्षे पौत्री प्रवरवपुषा देव भवता हते शोकक्रोध ग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं सखलु तपसि त्वान चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाधैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रात् अहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भिया यातं मत्वा स खलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ
मुनेर्वीणापाणेरधिगत भवद्भक्तिमहिमा स वै जात्या दैत्य शिशुरपि समेत्य त्वयि रतिम् गतस्त्वद्भक्तानां वरद परमोदाहरणताम्। सुरारीणां हास्यं तव चरणदास्यं निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुम् गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्तैव ववृधे अधीतेषु श्रेष्ठं किमित परिपृष्टेऽथ तनये भवद्भक्तिं वर्या अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगरा हारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासानिध्ये सपनुरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बाल प्रकरमखिलं त्वस्तुतिपरं रुषान्धप्राहैनं कुलहतककस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि स बलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् हरे क्वासौ सकल जगदात्मा हरिरिति प्रभिन्ते स्मस्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णु न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् हृदय माम्। स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्भोज भूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महा संरम्भिणी स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोम विकसत् वश्मा समाजृम्भथाः तप्त स्वर्ण सवर्ण घूर्णदतिरूक्षाक्षं सटाकेसर प्रोत्कम्प प्रनिकुम्बिताम्बरमहो जीयात वेदं वपुः व्याप्त महादरी सखमुखं खड्गोग्रवल्गन्महा जिह्वा निर्गमदृश्यमानसुमः दंष्ट्रायुगोढामरम् उत्सर्पद्वलिभङ्गभीषणहनुं ह्रस्वस्तवीयस्तर ग्रीवं पीवनदोषतोद्गतनख क्रूरांशुदूरोल्बणम् व्योमोल्लङ्घिघनाघनोपमघन प्रध्वाननिर्धावित स्पर्धालुप्रकरं नमामि भवत तन्नारसिंहं वपुः नूनं विष्णुरयं निहन्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृताः दोर्भ्यां पृथुभ्याममुम्
वीरो निर्गलितोदखड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवन ग्रासोद्यतं त्वामहो भ्राम्यन्तं दितिजाधमं पुनरपि प्रोगृह्य दौर्भ्यां जवात् द्वारेथोरुयुगे निपात्य नखरान् व्युत्खाय वक्षो भुवि निर्बिन्दन्नधिगर्भनिर्भरगल द्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहुजगत् संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटली चाखाद्यमाने त्वयि भ्राम्यद्भूमि विकम्बिताम्बुदिकुलं व्यालोलशैलोत्करम् प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वामध्ये सभमिद्धरोषमुषितं दुर्वारगुर्वारवम् अभ्येतुं न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषता भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समधाः स्तोत्रैरतोद्घायतः तस्या कामधियोऽपि ते निथवरम् लोकाय चानुग्रहम् एवं नाटितरौद्रचेष्टित विभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्त शुद्धा कृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम्। नरसिंहमूर्ति की जय। प्रहलाद महाराज की जय। नारायणाखिल गुरु भगवन् नमस्ते। सर्वत्र गोविंद नाम संकीर्तनम् गोविंदा गोविंदा।